केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्त स्वाध्याय पीठस्य शृंगेरी स्वाध्याय केन्द्रस्य प्रस्तुतिः स्वाध्याय पाठः ध्वनिपाठः। विषयः साहित्य दर्पणस्य प्रथम परिच्छेदः चतुर्थः ध्वनिपाठः। एतावत्पर्यन्तं वयं काव्यप्रयोजनं किम् इति विषये सम्यक्तया ज्ञानं प्राप्तवन्तः। इदानीं तर्हि तद् काव्यं किं भवति, तस्य काव्यस्य लक्षणं किम् इत्यस्माभिः द्रष्टव्यम्। तर्हि काव्यशास्त्रे बहवः ग्रन्थाः सन्ति। केषाञ्चन ग्रन्थानां नामानि तु वयं जानीमः, यथा नाट्यशास्त्रं, भामः काव्यालङ्कारः, रुद्रटालङ्कारः, उद्भटालङ्कारः, शृङ्गारप्रकाशः, ध्वन्यालोकः, काव्यप्रकाशः, सरस्वतीकण्ठाभरणं, रसगङ्गाधरः, साहित्यदर्पणः, कुवलयानन्दः, चित्रमीमांसा इत्याद्याः अनेके ग्रन्थाः सन्ति। तेषु सर्वेषु अपि ग्रन्थेषु भिन्नभिन्नप्रकारेण काव्यलक्षणम् उक्तम् अस्ति। तर्हि इदानीम् अस्माभिः कः ग्रन्थः पठ्यते? साहित्यदर्पणः पठ्यते। साहित्यदर्पणे किं काव्यलक्षणम् उक्तम् अस्ति इति अस्माभिः ज्ञातव्यम्। परन्तु अत्र आचार्यविश्वनाथः साक्षात् काव्यलक्षणं न वदति। किमर्थं? साहित्यदर्पणात् पूर्वमपि अनेके ग्रन्थाः रचिताः। इदानीम् उक्ताः सर्वे अपि ग्रन्थाः साहित्यदर्पणरचनात् पूर्वमेव रचिताः इति न, परन्तु केचन ग्रन्थाः पूर्वमेव रचिताः। के ते? उदाहरणार्थं नाट्यशास्त्रं, भामहालङ्कारः, रुद्रटालङ्कारः, उद्भटालङ्कारः, काव्यालङ्कारसूत्राणि, ध्वन्यालोकः, काव्यप्रकाशः, एते सर्वेपि ग्रन्थाः पूर्वमेव विरचिताः। तेषु अपि ग्रन्थेषु काव्यलक्षणम् उक्तम् अस्ति। तर्हि पुनः विश्वनाथेन किमर्थं वक्तव्यम् इति पृच्छेयुः केचन। कथं पृच्छेयुः? पूर्वमपि अनेके साहित्यशास्त्रीयग्रन्थाः विरचिताः। तेषु ग्रन्थेषु काव्यलक्षणानि उक्तानि। एवं काव्यलक्षणेषु उक्तेषु पुनः एकवारं विश्वनाथेन किमर्थं काव्यलक्षणं वक्तव्यम्? पूर्वाचार्यैः उक्तानि काव्यलक्षणानि किं सम्यक् न सन्ति वा इति अस्माकं सन्देहः भवेत्। अतः विश्वनाथः आदौ अन्येषाम् आचार्याणाम्, इत्युक्ते विश्वनाथात् पूर्वं ये आचार्याः आसन्, तेषाम् आचार्याणां काव्यलक्षणस्य खण्डनं कृत्वा तदनन्तरं स्वस्य काव्यलक्षणस्य उपस्थापनं करोति। तर्हि कस्यचित् काव्यलक्षणस्य खण्डनं करणीयम् इति चेत् काव्यलक्षणं किम् इति ज्ञातव्यम्। कस्यचित् दूषणं करणीयं चेत् तस्य गुणाः के, दोषाः के, कथं सः दुष्टः इति अस्माभिः ज्ञातव्यम्। कस्यचित् परिचयः एव नास्ति, तस्य दूषणं कर्तुं शक्यते वा? न शक्यते। अत्रापि स्थितिः एवमेव। आदौ आचार्यः विश्वनाथः मम्मटाचार्यस्य काव्यलक्षणं खण्डयति। तर्हि सः मम्मटाचार्यः कः? काव्यप्रकाशस्य कर्ता। मम्मटाचार्यः काव्यप्रकाशे यत् काव्यलक्षणम् उक्तवान् तद् काव्यलक्षणं सम्यक् नास्ति इति इदानीं विश्वनाथः प्रतिपादयति। किं स्वरूपम् इति जिज्ञासायां कश्चिदाह इत्यतः आरभ्यते। कश्चित् इत्युक्ते अत्र मम्मटाचार्यः इत्यभिप्रायः ज्ञातव्यः। तर्हि किम् उक्तं मम्मटाचार्येण काव्यलक्षणं तदस्माभिः द्रष्टव्यं। मूलग्रन्थे अस्ति, पङ्क्तिं पश्यामः। तददोषौ शब्दार्थौ
सगुणौ अनलङ्कृती पुनः क्वापि इति तद् इत्यनेन काव्यं गृह्यते काव्यं किं काव्यं शब्दार्थौ काव्यम् इदानीं मम्मटाचार्यस्य लक्षणं यदस्ति तददोषौ शब्दार्थौ सगुणौ अनलङ्कृती पुनः क्वापि इति तस्य अर्थं कथयन् अस्मि कस्य तददोषौ शब्दार्थौ सगुणौ अनलङ्कृती पुनः क्वापि इति कारिकायाः शब्दार्थौ तद् तद् इत्युक्ते काव्यं तर्हि काव्यं कीदृशं शब्दार्थौ काव्यम् इत्युक्तम् तौ शब्दार्थौ कीदृशौ भवतः इत्यस्य विशेषणानि दत्तानि कानि तानि विशेषणानि अदोषौ सगुणौ पुनः क्वापि अनलङ्कृती इति अदोषौ इत्यस्य अर्थः दोषरहितौ इति तस्य विग्रहः न विद्यते दोषः ययोः तौ अदोषौ इति बहुव्रीहिसमासः एवं चेत् शब्दार्थयोः यत्र दोषः न भवति पुनः द्वितीयं विशेषणम् उक्तं सगुणौ शब्दार्थयोः गुणः भवेत् कः गुणः माधुर्यम् ओजः प्रसादः इति काव्यगुणाः विद्यन्ते तेषु गुणेषु कश्चन गुणः भवेत् तेषु गुणेषु अन्यतमः गुणः काव्ये स्यात् इति पुनः अनलङ्कृती पुनः क्वापि इत्यस्य अयम् अभिप्रायः शब्दार्थयोः अलङ्कारः स्यात् अलङ्कारः कः उपमारूपकम् अनुप्रासः उत्प्रेक्षा इत्यादयः बहवः अलङ्काराः सन्ति तेषु अलङ्कारेषु कश्चन अलङ्कारः शब्दार्थयोः स्यात् इति पुनः क्वापि इत्यनेन एतदुक्तं सर्वत्र अलङ्कारो स्फुटरूपेण एव भवेयुः इति नास्ति अस्फुटरूपेण अपि भवितुम् अर्हन्ति इति तर्हि इदानीं किं लक्षणम् आगतं पुनः मूलग्रन्थे काव्यप्रकाशस्य लक्षणं द्रष्टव्यं काव्यलक्षणं किमस्ति तददोषौ शब्दार्थौ सगुणौ अनलङ्कृती पुनः क्वापि इति तर्हि दोषरहितौ गुणसहितौ सर्वत्र स्फुटालङ्कारयुक्तौ कुत्रचित् अस्फुटालङ्कारयुक्तौ अपि शब्दार्थौ काव्यं भवति इति काव्यलक्षणं सिद्धम् एतत् कस्य काव्यलक्षणं मम्मटस्य काव्यलक्षणं विश्वनाथस्य नास्ति ग्रन्थकारस्य नास्ति ग्रन्थकारात् पूर्वं कश्चन ग्रन्थकारः आसीत् मम्मटाचार्यः इति तस्य मम्मटाचार्यस्य काव्यप्रकाशे एतत् काव्यलक्षणम् उक्तम् अस्ति तर्हि एतस्य लक्षणस्य खण्डनम् इदानीं विश्वनाथः करोति सः अनन्तरं वदति इदं लक्षणं सम्यक् नास्ति इति कृत्वा अहं नूतनं लक्षणं वदामि इति स्वस्य लक्षणं वदति तर्हि परीक्षायाम् एवमपि प्रष्टुं शक्नुवन्ति मम्मटोक्तं काव्यलक्षणं किम् इति तदानीम् एतद् लेखनीयं तददोषौ शब्दार्थौ सगुणौ अनलङ्कृती पुनः क्वापि इति अस्तु तस्य खण्डनविचारः इतः परं प्रवर्तते एतच्चिन्त्यं मूलग्रन्थं पश्यामः एतच्चिन्त्यं तथा हि दोषरहितस्येव काव्यत्वाङ्गीकारे तत्र मम्मटस्य काव्यलक्षणे एकैकम् अपि पदं विश्वनाथः खण्डयति अदोषौ इति पदं सम्यक् नास्ति सगुणौ इति पदं सम्यक् नास्ति अनलङ्कृती पुनः क्वापि इत्यपि पदं सम्यक् नास्ति इति तर्हि प्रथमम् अदोषौ इत्यस्य खण्डनम् आरभते दोषरहितौ शब्दार्थौ काव्यम् इति सिद्धम् एवं सति दोषरहितस्य एव काव्यत्वाङ्गीकारे इत्यग्रे नयति एकं पद्यम् उदाहरणत्वेन पुनः स्वीकरोति किं तत् पद्यम् एकवारं पठामः अहं पदच्छेदं कृत्वा एव पठामि अतः किञ्चित् सावधानतया मूलग्रन्थम् अवलोकयन्तु ञकारः अयमेव
अयम् एव मे यत् अरयः तत्रापि असौ तापसः सः अपि अत्र एव निहन्ति राक्षसकुलं जीवति अहो रावणः धिक् धिक् शक्रजितं प्रबोधितवता किं कुम्भकर्णेन वा स्वर्गग्रावटिकाविलुण्ठनवृथा उच्छूनैः किं येभिः भुजैः इति पद्यम्। हनुमन्नाटकस्य इदं पद्यम् इति वदन्ति। हनुमन्नाटकम् इति नाटकं पूर्वम् आसीत्। सः ग्रन्थः सम्पूर्णरूपेण इदानीं न समुपलभ्यते। तस्य इदं पद्यम् इति विद्वांसः वदन्ति। तर्हि इदं पद्यं कः वदति इत्यस्माभिः अवलोकनीयम्। इदं पद्यं रावणः वदति। कदा? यदा श्रीरामचन्द्रः लङ्कां गत्वा सर्वान् राक्षसान् हत्वा लङ्कायाः विनाशं कुर्वन् भवति, तदानीं रावणस्य निर्वेदः इत्युक्ते दुःखभावेन इदं वदति। तर्हि अर्थः कः इत्यादौ ज्ञातव्यः। सामान्यरूपेण वेगेन अर्थं वदामि, किञ्चित् सावधानतया शृण्वन्तु। अयमेव न्यक्कारः। न्यक्कारः धिक्कारः। धिक्कारः स्यात् रावणस्य। रावणं धिक्। किमर्थं? यदरयः तत्राप्यसौ तापसः। रावणस्य शत्रवः भवन्ति इति कारणतः एव धिक्कारः स्यात्। रावणः देवान् अपि जितवान्। तादृशस्य वस्तुतः शत्रवः एव न भवेयुः, परन्तु इदानीं शत्रुः न शत्रवः सन्ति। तत्रापि असौ तापसः। असौ इत्यस्य एषः इत्यर्थः। एषः शत्रुः रामः कीदृशः? बलवान् वा? रामः बलवान् इति वयं जानीमः, रावणः न जानाति स्म। तापसवेषं धृतवान्, तपस्वी इव अस्ति। सः कथं दशकण्ठस्य बलवतः रावणस्य शत्रुः भवितुम् अर्हति? अतः रावणस्य धिक्। न्यक्कारः। रावणं धिक्। रावणस्य न्यक्कारः इति वदति। सोऽपि अत्रैव निहन्ति राक्षसकुलं। पुनः सः शत्रुः किं कुर्वन्नस्ति? राक्षसकुलं निहन्ति। राक्षसकुलं रावणस्य सेनां किं करोति? निहन्ति, नाशयति। कुत्र? रावणः अन्यस्मिन् राज्ये गतवान्, तस्मिन् राज्ये रावणस्य सेनायाः नाशः अभवत्। दुःखं किञ्चिदिव न्यूनं भवेत्, परन्तु रावणस्य राज्यम् एव आगत्य, सोऽपि अत्रैव इत्युक्तं, रावणस्य राज्यमेव आगत्य रावणस्य सेनां नाशयन्नस्ति। जीवत्यहो रावणः। एतत् सर्वं पश्यन्नपि रावणः जीवन्नस्ति खलु इति तस्य दुःखं भवति रावणस्य। पुनः धिक् धिक् शक्रजितं। शक्रजितं धिक्। शक्रजित् कः? रावणस्य पुत्रः, मेघनादः। इन्द्रजित् इत्यपि कथ्यते। शक्रः इन्द्रः, मेघनादः। तमपि धिक्। सः कीदृशः? इन्द्रमेव जितवान्, परन्तु लक्ष्मणं जेतुं न शक्तवान्। लक्ष्मणः शक्रजितं मारितवान्। धिक् धिक् शक्रजितम्। अतः तस्मै अपधिक्। प्रबोधितवता किं कुम्भकर्णेन वा? कुम्भकर्णः कीदृशः? महाबलवान्, महाकायः। तेन अपि किमपि कर्तुं न शक्तम्। निद्रायां चेत् किमपि कर्तुं न शक्यते कुम्भकर्णेन, परन्तु सः निद्रायां नासीत्। सः प्रबोधितः, उत्थापितः निद्रातः। तथापि सः कुम्भकर्णः किमपि कर्तुं न शक्तवान् इति कृत्वा
कुम्भकर्णम् अपि धिक् किं कुम्भकर्णेन वा स्वर्गग्रावटिका विलुण्ठनवृथोच्छूनैः किमेभिर्भुजैः उच्छूनैः भुजैः किम् एतैः भुजैः रावणस्य 10 शिरांसि 20 हस्ताः च भुजाः आसन् हस्ताः आसन् ते हस्ताः कीदृशाः उच्छूनाः इत्युक्ते शक्तियुताः किं कृतवन्तः पूर्वं स्वर्गं ग्रावटिकां कृतवन्तः ग्रावटिका इत्यस्य लघुग्रामः क्षुद्रग्रामः इत्यर्थः ग्रामे चेत् समृद्धिः भवति क्षुद्रग्रामे चेत् किमपि न भवति स्वर्गम् इन्द्रस्य नगरीं सम्पद्भरितां ग्रावटिकावत् कृतवान् रावणः कैः कृतवान् स्वकीयभुजैः कृतवान् तैः भुजैः अपि अद्य किमपि प्रयोजनं नास्ति तेषु भुजेषु सत्सु अपि किमपि प्रयोजनं नास्ति अतः धिक् करान् धिक् इति वदति रावणः इति इदम् एकं सुन्दरं पद्यं काव्यस्य उदाहरणं परन्तु मम्मटस्य काव्यलक्षणं मनसि संस्थाप्य इदं पद्यं विचारयामः चेत् एतद् काव्यमेव भवितुं नार्हति पश्यतु इदं सुन्दरं पद्यम् एतादृशं किञ्चन सुन्दरं पद्यं काव्यमेव भवितुं नार्हति किमर्थम् अत्र दोषः कश्चन अस्ति कः दोषः विधेया विमर्शदोषः इति अविमृष्टविधेयांशत्वम् इति काव्ये बहवः दोषाः सन्ति ते दोषाः के इति साहित्यदर्पणस्य 6 परिच्छेदे विवरणं कृतम् अस्ति तेषु काव्यदोषेषु अन्यतमः दोषः भवति एषः विधेया विमर्शदोषः अथवा अविमृष्टविधेयांशत्वम् इति दोषः कथम् एषः दोषः काव्ये भवति काव्ये विधेयः अंशः काव्ये अथवा वाक्ये विधेयः अंशः इति कश्चन भवति उद्देश्य अंशः इति कश्चन भवति पिता पूज्यः इति वाक्यमस्ति चेत् पूज्यः इति विधेयः भागः किमर्थं पूजा विधीयते खलु अतः पूज्यः इति विधेयः भागः उद्देश्यं कम् उद्दिश्य पूजा विधीयते पितरम् उद्दिश्य पूजा विधीयते अतः पिता इति उद्देश्यम् उद्देश्य विधेययोः पौर्वापर्यक्रमः अस्ति इत्युक्ते उद्देश्यम् आदौ प्रयोज्यं विधेयं तदनन्तरं प्रयोज्यम् इति तर्हि पिता पूज्यः इत्यत्र चिन्ता नास्ति पिता इति उद्देश्यम् आदौ अस्ति पूज्यः इति विधेयम् अन्ते अस्ति ञक्कारो ह्ययम् इति अस्ति अत्र अयम् इति विधेयः अंशः ञक्कारः इति विधेयः अंशः क्षम्यतां सम्यक् श्रोतव्यं ञक्कारः इति विधेयः अंशः अयम् इति उद्देश्यांशः ञक्कारो ह्ययम् पद्यस्य आरम्भे एव अस्ति आरम्भे विधेयः अस्ति वा उद्देश्यम् अस्ति वा विधेयः अस्ति ञक्कारः इति विधेयः अन्ते भवेत् तद् आदौ अस्ति अत्र ञक्कारो ह्ययम् इति पद्ये अतः उद्देश्य विधेययोः पौर्वापर्यव्यत्ययः इतस्ततः प्रयोगः कृतः इति कृत्वा अत्र अस्मिन् पद्ये विधेयाविमर्शदोषः अस्ति अतः एतत् पद्यं काव्यमेव भवितुं नार्हति तत्र अव्याप्तिर्लक्षणदोषः इति ग्रन्थकृत् वदति तर्हि अव्याप्तिः इति लक्षणदोषः कः इति वयम् अग्रिमकक्षायां श्रोष्यामः धन्यवादाः मधुरभाषा संस्कृतं मृदुलभाषा संस्कृतं मृदुलमधुरमनोहरामृततुल्यभाषा संस्कृतम्